मारुतिस्तोत्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं बातात्मजं बानरयूथमुख्यं श्रीरामधूतं शरणं प्रपद्धले ॐ नमो भगवते वचित्रवीरहनुमते प्रभा प्रज्वलाय प्रतापवज्रदेहाय अञ्जनी गर्वसम्भूताय प्रकटविक्रमवीरदैत्यदानवयक्षरक्षोगन गृहे बन्धनाय वन्धनाय प्रेतगृहबन्धनाय पिशाचगृहबन्धनाय शाङ्कनीकनी वन्धनाय काङ्कनी कामनी गृहबन्धनाय वन्धनाय ब्रह्मराक्षसगृहबन्धनाय चोरगृहबन्धनाय मारीगृहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्पमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्पमुखबन्धन लङ्काप्रसादावञ्जन कामुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं मिस्त्रय आकर्षय आकर्षय शत्रून् मर्थय मर्थय मारय मारय चूरनय चूरनय खे खे श्रीरामचन्द्राघया मम कार्यसिद्धिं कुरु कुरु ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रः फट स्वाहा विचित्रवीर्हनुमन् मम सर्वशत्रून् भस्म कुरु कुरु हन हन हुं स्वाहा एकादशशतवारं जपित्वा सर्वशत्रून् वशमानयती न